విశాఖలోని ఆనందపురం మండలం గంభీరంలో గల హరే కృష్ణ వైకుంఠంలో చైతన్య భవనం ప్రారంభోత్సవం, శ్రీ రాధాకృష్ణ విగ్రహ ప్రాణ ప్రతిష్ఠ మహోత్సవం అంగరంగ వైభవంగా జరిగింది. ఈ నెల 18వ తేదీ వరకు పలు కార్యక్రమాలు జరుగుతాయని హరే కృష్ణ మూవ్మెంట్ సంస్థ ప్రతినిధులు తెలిపారు. తొలి రోజు కార్యక్రమం వాస్తు యజ్ఞంతో ప్రారంభించారు. ఇల్లు కట్టడం వల్ల కలిగే 3 రకాల దోషాల నివారణ కోసమే వాస్తు హోమం నిర్వహించామని సంస్థ ప్రతినిధి అంబారీష దాస తెలిపారు. मध्ये ॐ भू स्वाहा, ॐ भो स्वाहा, ॐ स्व स्वाहा, ॐ भूर्भुवस्व स्वाहा। अग्निं ध्यानं कृत्वा ॐ चत्वारि शृङ्गत्रयोऽस्य पादद्वे शीर्षे सप्तहस्तास्य त्रिपादोर्षभोरोरवीति देवो मर्त्यागम् आविवेश। मेषारूढं च वक्त्राङ्गं जातवेदसमन्वयं त्रिशीर्षकं सप्तजहस्तं त्रिपादं सप्तजिह्वकम्। महावादर्शस्वामिने नमः। ध्यायामि, दानं समर्पयामि। पादयोः पाद्यं पादं समर्पयामि। हस्तयोः अर्घ्यम् अर्घ्यं समर्पयामि। मुखे आचमनीयमाचमनं समर्पयामि। स्नपयामि। आपो इष्टामयो भोस्तान ऊर्जे ददातनः महिर्णशुषे योऽश्वतमोरसस्य भागतेनः उषतीर्वमातरः तस्मारङ्गमामवस्तक्षतिन्वता आपो जनता जनः। उपचारकस्नानं समर्पयामि। वस्त्रार्थे सुवः त्रिगुंशद्धाम विराजति वाक्पतङ्गाय शिष्ये प्रत्यस्य महद्यभिः अस्य प्राणादपान्यन्त्यन्तश्चरति रोचन व्यक्यन्महिषस्वः यत्त्वा आक्रुद्धा परोपमन्युना यधवत्य सुकल्पमग्ने तत्त्वा पुनस्तोधीपयामसि यत्ते मन्य परोक्तस्य पृथिवीमनुदध्वसे आदित्या विश्वे तद्धेव। भगवान देव।